मंत्र नहीं, ये स्कंदमाता का दिव्य मंत्र है। इस मंत्र को आज सुन लिया तो आपके पुत्रों को दिव्य वरदान मिल जाएगा। क्योंकि भगवान स्कंद, जो कुमार कार्तिकेय के नाम से जाने जाते हैं, भगवान कार्तिकेय देव असुर संग्राम के दौरान देवताओं के सेनापति थे। भगवान स्कंद की माता होने के कारण मां दुर्गा के इस स्वरूप को स्कंद माता के नाम से जाना जाता है। भक्तों, स्कंद माता की पूजा से साधक का मन समस्त लौकिक, सांसारिक और मायिक बंधनों से मुक्त होता है। माँ दुर्गा का पांचवां स्वरूप स्कंद माता है। माँ इस स्वरूप में चार भुजाधारी कमल के पुष्प पर बैठती हैं, इसलिए माँ के इस स्वरूप को पद्मासना देवी भी कहा जाता है। देवी स्कंद माता की गोद में भगवान कार्तिकेय भी बैठे हुए हैं। जो भी भक्त माँ के इस स्वरूप की पूजा करते हैं वो भगवान कार्तिकेय का भी आशीर्वाद प्राप्त करते हैं। मान्यता है कि स्कंद माता की आराधना व्यर्थ नहीं जाती है। भक्तों, नवरात्रि के पांचवें दिन या किसी भी दिन स्कंद माता के इस दिव्य मंत्र का जो भी भक्त एक माला का जाप करते हैं या मंत्र उच्चारण पाठ को श्रवण करते हैं, उनके पुत्रों को दिव्य वरदान प्राप्त होता है। संतान सुख की प्राप्ति एवं सभी मनोकामनाओं की पूर्ति होने के साथ साथ सभी सुखों की प्राप्ति शीघ्र होती है। भक्तों, मंत्र उच्चारण पाठ को सुनते समय स्कंद माता का ध्यान करते हुए अपने पुत्र एवं सभी संतानों की सदैव रक्षा होने के साथ साथ सभी मनोकामनाओं को पूर्ण करने की विनती स्कंद माता से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होने लगेगी, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी दिव्य मंत्र है। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित कर द्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। अगर आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए चिंताओं से मुक्त होकर माता पर भरोसा रखें। स्कंद माता आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगी भक्तों।